अद्य वयं पुनः सप्तमी कक्षायां संस्कृत विषयं आधारीय चतुर्थे पाठे माहेश्वर सूत्राणि इति पाठः पठिष्यामः। माहेश्वर सूत्राणि यथा माहेश्वर इति महादेवस्य शिवस्य सूत्राणि यथा नामः तथा कामः। यदा महादेवन डम्बरु इति ताडितवान् तदा स्वयमेव एव चतुर्दश सूत्राणां प्रादुर्भवं जातम्। तदा वयम् अद्य चतुर्दश माहेश्वर सूत्राणि प्रथमं आदर्शवाचनं करिष्यामः। तदनन्तरे अग्रे के प्रश्नाः तथा के चतुर्दश सूत्राणां कार्यं भवति इति ज्ञास्यामः। तदा आगच्छन्तु छात्राः माहेश्वर सूत्राणि पठिष्यामः। आगच्छन्तु। माहेश्वर सूत्राणि तदा छात्राः माहेश्वर सूत्राणि मया सह भवन्तः अपि वदन्तु। ऐ उण् रील् रिक् ए ओं ऐ औच् अयवरट् लण् इयमगणनं जभय घडधस् जबगडधस् खप छटथ चटतव कपय शशशर हल इति माहेश्वर सूत्राणि। तदा एकवारं पुनः पठिष्यामः किञ्चित् तीव्रस्वरेण यथा डमरुवादनं भवति तथैव वयं पठिष्यामः। ऐ उण् रील् रिक् ए ओं ऐ औ छायवारट् लण् यमगणनं झभय घडदस् जबघडदस् खप छटत चटतौ कपय शशशर हल इति माहेश्वर सूत्राणि। तदा छात्राः चतुर्दश माहेश्वर सूत्राणि ही सन्ति। अतः वयं चतुर्दश माहेश्वर सूत्राणिम् आधारीकृत्वा अग्रे पाठे के प्रश्नाः निर्माणं भवति इति वयं ज्ञास्यामः। तदा छात्राः आगच्छतु। ऐ उण् रील् रिक् ए ओं इति चतुर्दश माहेश्वर सूत्राणि स्मरित्वा वयं प्रत्याहार निर्माणम् अपि करणीयः। अ इ ऊण् यदा वयं प्रत्याहारं निर्माणं कुर्मः तदा अन्तिम अक्षरः सूत्रस्य हलन्त वर्तते तं परित्यज्य। यदा अच् प्रत्याहारस्य के हे अक्षरः अहं वदामि ऐ उ रील् रि ए ओ ऐ औ इति अच् प्रत्याहारः। तदा अणे के अंगे इति सम्मिलितं नास्ति यथा ऐ उण् इति अणे रिल्रिक् के ए ओङ्
इति अलंत स्वरान परित्यज्यम शेष आयु रिलरी एवं आयोच इति अचह प्रत्याहार। माहेश्वर सूत्राणि अनेकानि प्रत्याहाराः भवन्ति तदा अस्माकं पाठस्य महत्वपूर्णं विषयं किं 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 सप्तम्यां कक्षायां कृते किं पाठनीयम् अस्ति इति वयं पठामः। स्वरः कः भवन्ति प्रश्नः अपि भवन्ति तदुत्तरमपि अत्र लिखितम् अस्ति। अचः स्वराः भवन्ति तदा छात्राः प्रश्नः किं स्वरः किं स्वरः किं अचः स्वराः भवन्ति स्वराः किं भवन्ति अचः स्वराः भवन्ति अचः स्वराः भवन्ति स्वराः के अ इ उ रिल रि इति अचः अ इ उ रिल रि इति अचः स्वरः। ये अच् प्रत्याहारे सन्ति ते स्वराः। अ इ उ रिल रि ए औ ऐ औ एते स्वराः अच् स्वरा अच् प्रत्याहारे आगच्छन्ति इति भवन्तः पूर्वमेव अवगच्छन्ति। मया पूर्वमेव उक्तवान् यत् अ इ उ रि लि ए ओ ऐ औ एते स्वराः अच् प्रत्याहारे हे सन्ति। ये स्वयं राजन्ते ते स्वराः स्वराणाम् उच्चारणं स्वतंत्रतया भवति स्वराणाम् उच्चारणं स्वतंत्रतया भवन्ति हि छात्राः इति अवश्यमेव अवगन्तव्याः। स्वयं राजन्ते ये स्वयं राजनवत् स्वतंत्रं भवति हि इति स्वराः स्वराणाम् उच्चारणं स्वतंत्रतया भवति इति कृते ये स्वराः। स्वराः कति हि स्वराः कति हि स्वराः त्रयः भवन्ति हि ह्रस्व दीर्घ प्लुतः। ह्रस्वः के यस्मिन् एकमात्रिकः अथवा एकमात्रिकः स्वराः ह्रस्वः भवति एकमात्रिका स्वरः ह्रस्वः भवति। एकमात्रिकः स्वरः के स्वराः पठिष्यामः अ इ उ रि लि इति। ह्रस्वे एकमात्रिकः स्वरः आगच्छन्ति ये अ इ उ रि लि इति ह्रस्वः स्वराः। दीर्घाः स्वराः के भवन्ति ये द्विमात्रिकः स्वराः दीर्घाः स्वराः भवन्ति। द्विमात्रिका इति को अर्थ है आगच्छन्तु पठिष्यामः आ इ उ रि ए ऐ ओ औ अर्थात् यस्मिन् शब्दे उच्चारणे द्वे शब्दानां समयं भवति उच्चारणकाले यदा द्वे एक शब्दस्य उच्चारणं भवति तथा एकम एकम कृत्वा द्वे शब्दस्य उच्चारणं समयः जातं ते शब्दाः दीर्घः द्विमात्रिकः स्वरः भवन्ति। अतः भवन्ति सर्वे अवगच्छन्ति एव आ इ उ रि अर्थात् अ इति एकमात्रिका
ए प्लस ए अर्थात आ द्वे आकारस्य समयं भवति यस्मिन् ये आ इति दीर्घाः। अतः भवन्तः सर्वे अवगच्छन्ति एव, बच्चों आप समझ गए होंगे, जिसमें एक मात्रा का समय लगे वो एक मात्रिक स्वर होते हैं, जैसे ए ई उ री ली आदि। दीर्घा यानी द्विमात्रिक, जिस शब्द को बोलने में, जिस स्वर को बोलने में दो मात्राओं का समय लगता है, ऐसे स्वर को द्विमात्रिक स्वर कहते हैं। तो बच्चों आ ई उ री ए ऐ ओ औ, इन शब्दों को बोलने में दो मात्राओं का समय लगता है। इति कृत्वा दीर्घः एते स्वराः आ ई उ री ए ऐ ओ औ इति भवन्तः सर्वे अवगच्छन्ति एव। तदा अग्रेहे पठिष्यामः प्लुतः। प्लुतः किम्? प्लुतः त्रिमात्रिकः स्वराः प्लुतः भवन्ति। त्रिमात्रिकः स्वराः प्लुतः भवन्ति अर्थात अ प्लस ए प्लस ए इति त्रयः अकाराः वदनकाले यः समयं जातम् इति त्रिमात्रिकः स्वरः प्लुतः भवन्ति यथा अ उ री इति त्रयः लिखितं मया ए अग्रे त्रयः त्रयः इति भावः त्रिमात्रिकः ई इति त्रयः लिखितं उ इति त्रयः लिखितं अर्थात त्रिमात्रिकः स्वरः एतेषां शब्दानां उच्चारण समये त्रिमात्रिकः समयं जातम् इति त्रिमात्रिकः स्वरः भवन्ति इति कृत्वा स्वरः द्वाविंशति भवन्ति। छात्रः स्वरः कति भवन्ति? द्वाविंशति अर्थात 22। स्वर कितने होते हैं? 22 होते हैं। स्वर 22 होते हैं। उदाहरण अत्र उदाहरणम दद्यामः यत्र ह्रस्व दीर्घ प्लुतः इति उदाहरणम अस्ति। दधि अस्ति, दधि अस्ति, दधि इति ह्रस्व इकारः, दधि इति ह्रस्व इकारः। कुमारी सेते इति कुमारी शब्दे दीर्घ इकारः, कुमारी शब्दे दीर्घ इकाराः। आगच्छ देवदत्ता अत्र लेखनी अस्ति, आगच्छ देवदत्ता अत्र लेखनी अस्ति, अत्र देवदत्ता प्लुतः स्वरः अस्ति इति कृत्वा छात्रः भवन्तः सर्वे समीचीनतया अवगच्छन्ति एव। धन्यवादः भवन्तः।